भगवते वासुदेवाय। सूत उवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टं नारदाय महात्मने कुमारा ऊजुः अथ ते वर्ण्यते स्माभिर्महिमा शुकशास्त्रजा यस्य श्रवणमात्रेण मुक्तिकरतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिश्चित्तं समाश्रयेत्। ग्रन्थोऽष्टादशसहस्रो 12 स्कन्धसंहिता परीक्षितशुकसंवाद शृणु भागवतं च तत्। तावत् संसारचक्रेऽस्मिन् भ्रमते अज्ञानतः पुमान् यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणं किं श्रुतेर्बहुभिः शास्त्रे पुराणैश्च भ्रमावहे एकं भागवतं शास्त्रं मुक्तिदानेन गर्जते कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधना यावत् न श्रूयते सम्यक् श्रीमद्भागवतं नरेः न गङ्गा न गया काशी पुष्करं न प्रयागगं शुकशास्त्रकथायाश्च फलेन समदां नये सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द हरि ओम्।